नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। श्री गुरुभ्यो नमः। हरिः ओम। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्यास्वरूपान्तां शारदां प्रणमाम्यहम्। ओं नमो भगवते रामकृष्णाय। सर्वेषां भवतां हार्दं स्वागतम्। रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थाने संस्कृत दर्शन विभागे अद्य प्रभृति संस्कृत सप्ताहः आचर्यते। रामकृष्ण मिशन संस्थायाः प्रतिष्ठापनस्य 25-तमवर्षस्य संस्मरणार्थं कश्चन विशेषप्रकल्पः आयोजितः। संस्कृतभाषायाः संस्कृतेश्च प्रचारणं प्रसारणं करणीयम् इति तस्य प्रकल्पस्य लक्ष्यम्। तस्य अंगत्वेन अस्मिन् वर्षे अयं सप्ताहः आचर्यते। इमं कार्यक्रमं वयं पवित्रवेदघोषेण प्रारभामहे। वेदघोषार्थमाहूयन्ते विभागीयाश्छात्राः। श्रीगुरुभ्यो नमः। हरिः ओं। सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शांति शांति शांतिः। ओम यश्छन्दसां वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात् सम्बभूव समेन्द्रो मेधया आस्पृणोतु अमृतस्य देवधारणो भूयासम् शरीरं मे विचर्षणं जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवं ब्रह्मणः कोशोऽसि मेधया पिहितः श्रुतं मे गोपाय। ॐ शान्ति शान्ति शान्तिः। ओम मेधा देवी जुषमाणा न आगात् विश्वाचे भद्रासु मनस्यमाना त्वया जुष्टानुदमाना दुरुक्तान् बृहद्वदेम विदथे सुवीराः। त्वया जुष्टऋषिर्भवति देवि त्वया ब्रह्मा गतश्रीरुतत्वया। त्वया जुष्टश्चित्रं विन्दते वसुसानो जुषस्वद्रविणो न मेधे। मेधां म इन्द्रो ददातु मेधां देवी सरस्वती। मेधां मे अश्विना बुभावा धत्तां पुष्करस्रजा। अप्सरासु च या मेधा गन्धर्वेषु च यन्मनः। दैवी मेधा सरस्वती सा मां
मेधासुरभिर्जुषतागस्वाहा आमा मेधासुरभिर्विश्वरूपा हिरण्यवर्णा जगति जगम्या ऊर्जस्वती पयसा पिन्वमाना सामा मेधासु प्रतीकाजुषन्ताम् ॐ शान्ति शान्ति शान्तिः। ॐ श्रद्धयाग्निः समिध्यते श्रद्धया विन्दते हविः श्रद्धां भगस्य मूर्धनि वचसा वेदयामसि प्रियग्श्रद्धे ददतः प्रियग्श्रद्धे दिदासतः प्रियं भोजेषु यज्वसो इदम् उदितं कृधि यथा देवा असुरेषु श्रद्धामुग्रेषु चक्रिरे एवं भोजेषु यज्वसो अस्माकमुदितं कृधि श्रद्धान् देवा यजमानाः वायुगोपा उपासते श्रद्धागुं हृदयया कूत्या श्रद्धया हूयते हविः श्रद्धां प्रातर्हवामहे श्रद्धां मध्यन्दिनं परे श्रद्धागुं सूर्यस्य निमृचे श्रद्धे श्रद्धापये हमा श्रद्धा देवानधिवस्ते श्रद्धा विश्वमिदं जगत् श्रद्धां कामस्य मातरम् हविषा वर्धयामसि। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। सस्वरं कृष्णयजुर्वेदीयं मेधासूक्तं श्रद्धासूक्तं च पठितवद्भ्यः छात्रेभ्यः धन्यवादाः। सम्प्रति श्रीमद्विवेकानन्दस्वामिभिः विरचितं श्रीरामकृष्णस्तोत्रं गायति स्वामी सर्वभद्रानन्दमहाराजः। यतिवरः अयम् अस्माकं संस्थायाः अङ्कीयतन्त्रज्ञानकेन्द्रस्य अध्यक्षत्वेन सेवते। इदञ्च भगवत् श्रीरामकृष्णस्तोत्रं स्वामीचरणैः बेलूरमठस्य दक्षिणकोणे नीलाम्बरमुखर्जी उद्यानगृहे विरचितमासीत्। आचण्डाला प्रतिहतरयो इत्यादि इदं स्तोत्रं गायति स्वामी सर्वभद्रानन्दमहाराजः। आचण्डाला प्रतिहतरयो यस्य प्रेम प्रवाहः लोकातीतोऽपि अहनजः लोककल्याणमार्गम् त्रैलोक्येऽपि अप्रतिममहिमा जानकी प्राणबन्धो त्रैलोक्येऽपि अप्रतिममहिमा जानकी प्राणबन्धो भक्त्या ज्ञानं
वृतवरवपुः सीतया यो हि रामः भक्त्या ज्ञानं वृतवरवपुः सीतया स्तब्धीकृत्य प्रलयकलितं वाहवोत्तं महान्तं हेत्वा रात्रिं प्रकृतिसहजा अन्धकामे श्रमे गीतं शान्तं मधुरमपि यः सिंहनादं जगद्जे गीतं शान्तं मधुरमपि यः सिंहनादं जगद्जे सोऽयं जातः प्रथितपुरुषो रामकृष्णस्त्विदानि सोऽयं जातः प्रथितपुरुषो रामकृष्णस्त्विदानि नरदेव देव जय जय नरदेव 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 नरदेव जय जय शक्ति समुद्र समोत्तरंग प्रोज्वल भक्ति शक्ति समुद्र समोत्तरंग दर्शित प्रेम विजृंभितरंग संशय राक्षस संशय राक्षस नाशमात्रं यामि गुरुं शरणं भव वैद्य यामि गुरुं शरणं भव वैद्य नरदेव देव जय जय नरदेव नरदेव देव जय जय नरदेव नरदेव देव जय जय नरदेव अद्वय तत्व समाहित चित्तं प्रोज्वल भक्ति पटावृत वृत्तम् अद्वय तत्व समाहित चित्तं प्रोज्वल भक्ति पटावृत वृत्तम् कर्म कलेवरमाद्भुतचेष्टं कर्म कलेवरमाद्भुतचेष्टं यामि गुरुं शरणं भव वैद्य यामि
श्रीमद् विवेकानंद स्वामी विरचितं भगवत् श्री रामकृष्ण स्तोत्रं सुमधुरं गीतवते सर्वभद्रानंद महाराजाय धन्यवादाः। संस्कृतसप्ताहस्य उद्घाटनसत्रे अस्माकं मध्ये अत्र उपस्थितः अस्ति विद्वान् डॉक्टर के उन्निकृष्णन् महोदयः। महोदयस्य हार्दं स्वागतं व्याहरामः। अस्मिन् कार्यक्रमे पूज्यैः श्रीमदात्मप्रियानन्दस्वामिभिः उपस्थातव्यमासीत्। अनिरीक्षितेन आपतितेन केनचित् कार्यक्रमेण ते बद्धाः अधुनावधि आगन्तुं न प्राभवन्। आशास्महे यत् कालेन आगच्छेयुः। पूज्यानां स्वामिनां च तेषाम् अनुपस्थितौ सम्प्रति श्रद्धापुरस्सरं स्वागतं व्याहरामः। अस्मिन् उद्घाटनसत्रे आगम्य सुमधुरं मङ्गलाचरणं कृतवतः सर्वभद्रानन्दस्वामिनः अपि हार्दं स्वागतम्। अत्रोपस्थिताः सन्ति सम्मान्याः विद्वांसः, विभागीयाः अध्यापकाः, तेषां सर्वेषां च हार्दं स्वागतं व्याहरामि। विभागीयाः शोधच्छात्राः, छात्राः, सेवाव्रतिनः, कर्मचराः, सर्वेषां कृते हार्दं स्वागतं व्याहरामः। मुख्य अतिथिः अस्मिन् कार्यक्रमे डॉक्टर के उन्निकृष्णन् महोदयः तिरुवनन्तपुरे सर्वकारीय संस्कृत महाविद्यालये उपप्राचार्यत्वेन सेवमानः, सम्प्रति निवृत्तः अपि संस्कृतं शास्त्राणि च सेवमानः राजते। महोदयस्य अयं विशेषः, इदं तेषां वैशिष्ट्यं, तेषां पूर्वजाः सर्वेपि संस्कृतज्ञाः। केरलराष्ट्रे तेषां यः परिवारः अथवा यः वंशः पूर्णोपि संस्कृतज्ञः वंशः अस्ति। इदं तेषां वैशिष्ट्यम्। एवंभूतः संस्कृतसप्ताहस्य उद्घाटनसत्रे अत्र उपस्थितः इति महतः सन्तोषस्य अवसरः। काञ्ची कामकोटिपुरस्कारः, संस्कृतभागवतसप्ताह कोकिलः इत्यादिभिः बहुभिः पुरस्कारैः महोदयः सभाजितः। तस्य विद्यन्ते अनेके ग्रन्थाः, शोधपत्राणि च। महोदयं प्रति पुनः हार्दं स्वागतं व्याहरामि। संस्कृतसप्ताहः इति कार्यक्रमः प्रारब्धः अद्य सेप्टेम्बर् मासस्य 4 दिनाङ्कपर्यन्तं प्रचलिष्यति। प्रत्यहम् अपराह्णे 3 सार्धचतुर्वादनं यावत् कार्यक्रमः भवति। सम्प्रति काले विश्वस्मिन् विश्वे संस्कृतभाषा आद्रियमाणा। विज्ञानिनः, भाषातत्त्वज्ञाः, दार्शनिकाः इति एवं प्रकारेण सर्वेपि संस्कृतस्य महिमानं सम्प्रति जानन्ति, ज्ञातुमिच्छन्ति, अध्येतुं च कामयन्ते। एतादृशं महत्त्वं संस्कृतस्य सा देवभाषा इति उच्यते। श्रीमद् विवेकानंद स्वामी चरणैः एकत्र एवमुदीरितं, द परफेक्ट वेहिकल ऑफ रिलीजियस थॉट
इति ते वदन्ति। इत्युक्ते श्रेष्ठं माध्यमं कस्य? धर्मस्य, धर्मचिन्तनस्य। अत एव वेदकालीनाः ऋषयः समाधिस्थितौ यद् ज्ञानं प्राप्तवन्तः तत्सर्वमपि संस्कृतभाषानिबद्धस्वर्णाक्षरैः स्फुरितं तेषां मनसि इति शृणुमः। भारतं प्रत्यागताः स्वामिपादाः श्रीमद्विवेकानन्दस्वामिनः अमेरिकादिदेशेषु वेदान्तादिकं बोधितवन्तः। तदनु यदा भारतं प्रत्यागतं तैः संस्कृतस्य विषये एवम् उक्तं। संस्कृतशब्दानां ध्वनिमात्रमपि, द वेरी साउंड ऑफ संस्कृत वर्ड्स इति उक्तवन्तः। संस्कृतशब्दानां ध्वनिमात्रमपि जनेषु आदधाति गौरवं बलं तेजश्च इति वदन्ति। तद्वयं साक्षात् अनुभवितुं शक्नुमः। अपि च सम्प्रति काले विज्ञानिनः अपि संस्कृतं सर्वात्मना उपयोगी इति वदन्ति। कथं? संस्कृतशब्दस्य उच्चारणसमये शरीरे ये तरङ्गाः उत्पद्यन्ते तेषां यः प्रभावः शरीरे मनसि च सः अन्यथा न भवति। मनसः एकाग्रता सम्पादनार्थं, शरीरस्य मनसः च पवित्रता सम्पादनार्थं संस्कृतम् एव अनुकूलतमम् इति अनुभवसिद्धमिदम्। अतः सम्प्रति सर्वेपि संस्कृतं प्रति आकृष्टाः, संस्कृतम् अधीयानाः दृश्यन्ते। वयमपि अत्र नम्रभावेन संस्कृतसप्ताहम् आचरामः। अधुना अवसरः मुख्यातिथेः भाषणस्य। डॉक्टर के उन्निकृष्णन् महाभागः भाषते संस्कृतं संस्कृतसप्ताहश्च इति विषयमधिकृत्य। महोदय। सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। श्रीगुरोश्चरणाम्भोजं यस्यां दिशि विराजते तस्यै दिशे नमस्कुर्मः कायेन वचसा धिया। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना। अन्याश्च हस्तचरणश्रवणत्वगादीन् प्राणान्नमो भगवते पुरुषाय तुभ्यं। नमो नमः श्री गुरुपादुकाभ्यां। सर्वेभ्यो नमः। वेदिकायां विराजमानः अस्य संस्कृत दर्शनविभागस्य अध्यक्षः जपसिद्धान्तस्वामिनः एवमेव ब्रह्मानन्दस्वामिनः सर्वभद्रानन्दस्वामिनः येषां मधुरगीतं वयं आस्वादितवन्तः अनुभूतवन्तः। अत्र विवेकानंद शैक्षणिक शोध संस्थानस्य शोधछात्राः एवं अन्ये छात्राः तथा अध्यापक श्रेष्ठाः। प्रथमं तावत् सर्वेभ्यः
मम नमस्कारः। सौभाग्यमिदम् अस्मिन् पुण्यदिने अत्र आगन्तुम् अतिथिरूपेण यत्किञ्चित् भाषितुं सुवर्णसन्दर्भः प्राप्तः। संस्कृत सप्ताह आचरणं विश्वे सर्वत्र 2000तमवर्षादारभ्य संस्कृत सप्ताह आचरणं प्रचलति। पूर्वं तु इंदिरागान्धी महाभागया 1970तमे वर्षे 1969 तदा घोषितमासीत् प्रतिवर्षं श्रावणपूर्णिमा संस्कृत दिवसः भवतु। किमर्थं संस्कृत अध्ययन अध्यापन प्रचरणस्य अनिवार्यताम् अनुपेक्षणीयतां बोधयतु। तद्दिने वा सर्वे विश्वे संस्कृतं स्मरन्तु। तद्दिने वा सर्वेपि संस्कृतोन्मुखाः भवन्तु। तत्परं 2000तमं वर्षं संस्कृतवर्षम् आसीत्। भवन्तः स्मरन्ति इति मन्ये। डॉक्टर मुरली मनोहर जोशी महाभागः शैक्षणिक विभागस्य मन्त्रिवर्यः आसीत्। तस्मिन् वर्षे संस्कृत सप्ताह आचरणस्य आरम्भः जातः। एवं 23 वर्षेभ्यः संस्कृत सप्ताह आचरणं प्रचलति भारते। साम्प्रतं न केवलं भारते, विश्वे सर्वत्र। पूर्वं तु देशीय संस्कृत दिन आचरणमासीत्। इदानीं विश्व संस्कृत दिवसत्वेन आचरणं समारब्धम्। गतदिने ह्यः प्रधानमन्त्रिणा नरेन्द्रमोदी महाभागेन मनोगत भाषणे मन की बात इति भाषणे बहु समयं यावत् संस्कृतस्य महत्त्वम् उद्घोषितमासीत्। विश्व संस्कृत दिवसस्य प्राधान्यमपि महत्त्वमपि तेन सम्यक् प्रतिपादितं तस्मिन् भाषणे। वयं धन्याः ये संस्कृत अध्ययनम् अध्यापनम् एवं अनुसन्धानं च प्रविष्टवन्तः। वयं सर्वे धन्याः। यतः वयं सामान्याम् एकां भाषां न अधीयानः स्मः। वयं काञ्चित् विशिष्टां भाषाम् एव स्वीकृतवन्तः। पूर्वं तु संस्कृत भाषाध्ययनेन कः लाभः, किं प्रयोजनं, कुत्र आजीविका लभ्यते, कथं पश्चात् जीवनं कुर्मः संस्कृतम् अधीत्य इति महती चर्चा आसीत्। केचन उपहासमपि कुर्वन्ति स्म। एते मूर्खाः वृथा संस्कृत अधीयानाः, किं वा प्रयोजनं। किन्तु इदानीं कालः परिवर्तितः। इदानीं संस्कृत अध्ययनस्य नवोदयस्य कालः। विश्वे सर्वत्र सर्वे
സംസ്കൃതോന്മുഖാः जायमानाः सन्ति। वयं जानीमः अंतर्देशीय अंतर्राष्ट्रीय योग दिवसः इति। एवं योगशास्त्रस्य महान् प्रचारः विश्वे सर्वत्र। योगशास्त्रस्य अध्ययनाय, आयुर्वेदस्य अध्ययनाय, शिल्पशास्त्रस्य अध्ययनाय, एवं भारतीय विद्यानां सर्वासामपि अध्ययनाय अनिवार्यमस्ति संस्कृतम्। न केवलं प्राचीनविद्यानाम्, इदानीम् अध्यक्षपादैः श्रीचरणैः स्वामिपादैः उक्तम्, आधुनिकवैज्ञानिकाः अपि संस्कृताध्ययनम् आरब्धवन्तः। अयुण् ऋलक् एवम् इति माहेश्वरसूत्राणि इदानीं नासा इति वैज्ञानिकसंस्थायां वयं श्रोतुं शक्नुमः। ते सूत्रपाठम् आरब्धवन्तः। एवमेव वैज्ञानिकसंस्थासु अन्यत्र इदानीम् IIT, IIM इत्यादि संस्थासु अपि संस्कृत अध्ययनम् आरब्धवन्तः। तत्र इदानीम् अस्माकं पाठशालायां 50 अथवा 100 अथवा 200 छात्राः संस्कृताध्ययनं कुर्वन्ति, किन्तु वैज्ञानिकसंस्थासु शतशः सहस्रशः छात्राः संस्कृताध्ययनं कुर्वन्ति। ओन्लैन् द्वारा 3,000 छात्राः गतसप्ताहे संस्कृताध्ययनं कुर्वन्ति स्म। IIT कानपुर एवं सर्वत्र। अतः वयं सर्वेपि आत्माभिमानम् अनुभवामः संस्कृतछात्राः इति। भाग्यवन्तः इति वयम् अस्मानेव वदामः, यतः बहूनाम् आत्माभिमानं, संस्कृतछात्राणाम् आत्माभिमानः न दृश्यते। ते अत्यन्तं प्राचीनाः इति भावः अस्ति। अत्र तु अहं चिन्तयामि, अस्यां संस्थायाम्, अस्मिन् विश्वविद्यालये अत्यन्त आधुनिक उपाधिभिः संस्कृत अध्ययनं प्रचलति। NAC द्वारा भी A++ इति उपायनम् अथवा अंगीकारः प्राप्तः। महतः सन्तोषस्य विषयः, महतः अभिमानस्य विषयः। एवं संस्कृतं न केवलं देवभाषा, देवभाषा इति संस्कृतस्य प्रशस्तिः। देवभाषा देवानां भाषा इत्यर्थे नास्ति किल। संस्कृतं देवभाषा इति वयं किमर्थं वदामः? संस्कृतस्य कश्चित् प्रकाशः अस्ति, विशिष्ट चैतन्यमस्ति। देवाः इत्युक्ते ये प्रकाशन्ते ते देवाः। देवभाषा अपि सम्यक् प्रकाश्यमाना, प्रज्वाल्यमाना भाषा अस्ति। तस्याः भाषायाः प्रकाशः एव अन्याः भाषाः प्रकाशयति। भारते शतशः प्रादेशिकभाषाः सन्ति, किन्तु तासां सर्वासामपि भाषाणां प्रचोदयित्री, सवित्री, माता संस्कृतभाषा एव। अहं तु केरलात् आगच्छामि। केरले मलयाळम् इति तत्रत्य मातृभाषा, तत्र 85% संस्कृतमेव। संस्कृत शब्दकोशः एव मलयाळभाषायां। संस्कृतस्य प्रभावः एव नास्ति इति द्रविडभाषाभाषिणः वदन्ति, किन्तु तत्र अपि
35% 35% സംസ്കൃതമേവ. അതः സംസ്കൃതസ്യ ആശീർവാദം വിനാ, സംസ്കൃതമാതുഃ അനുഗ്രഹം വിനാ യാ കാപി കാചിത് ഭാരതീയ ഭാഷ ന ജീവതി, ന ജീവിതും ശക്നോതി. ഏവം സംസ്കൃതഭാഷാ ജീവതി വാ ന ജീവതി വാ ഇതി ചർച്ചാ ഏവ ന കരണീയ. യതഃ സർവത്ര ജീവതി സംസ്കൃതം, സർവഭാഷാസു, ആംഗലഭാഷായാമപ്പി ആംഗലഭാഷായാമപ്പി. ശതശഃ ഉദാഹരണാनि സन्ति. ഹൃത്ത് ഹാർട്ട് इति वदामः, भ्राता ब्रदर् इति वदामः. एवं कति कति पदानि सन्ति आङ्गलपदानि संस्कृतादागतानि. इदानीं लुक् इति वयं पश्यामः, लुक् इति संस्कृतधातुः एव किल. लोकयति, लोकः संस्कृतमेव. ये सर्वत्र सर्वभाषासु, जर्मन् भाषायामपि संस्कृतस्य प्रभावः, फ्रेञ्च् भाषायां संस्कृतस्य प्रभावः. एवं सर्वत्र संस्कृतम् इति वयं जानीमः. किन्तु दौर्भाग्यवशात् भारते तस्य अध्ययन अध्यापन प्रचरणादिकं मध्ये काले किञ्चित् न्यूनमासीत्. किन्तु इदानीं पुनरुज्जीवनस्य कालः, पुनरुज्जीवनस्य कालः. अतः निश्चयेन संस्कृतद्वारा भारतमातुः विजयवैजयन्ती अवश्यं स्थापयिष्यति, पुनरपि आगमिष्यति. यस्मिन् काले पूर्वं एषा भारताम्बा जगज्जननी आसीत्. विश्वस्य सर्वभागेभ्यः शतशः सहस्रशः विद्याकुतुकिनः अत्रैव आगच्छन्ति स्म. अत्रैव नलन्दा, तक्षशिला, पाटलीपुत्रम् इत्यादि विश्वोत्तर विश्वविद्यालयाः आसन्. तत्रैव अधीयानः आसन्. तन्मध्ये मुगल जनानां वा आङ्ग्लशासकानां प्रभावेण एवम् आङ्ग्लशासकानामेव केचन मूढाः भारतं जेतुं, भारतस्य उपरि विजयं प्राप्तुं, भारतपराजयार्थं भारतसंस्कृतेः नाशः, संस्कृतेः नाशाय संस्कृतस्य नाशः करणीयः इति चिन्तया बहुधा प्रयत्नं कृतवन्तः मेकाळे सदृशाः. तत्सर्वं समाप्तम्. इदानीं वयं सर्वेपि संस्कृतछात्राः, संस्कृत अध्यापकाः दृढप्रयत्नं कुर्मः. संस्कृतं सरलं, संस्कृतं साध्यं, संस्कृतम् अनिवार्यम्. एवं मन्त्रत्रयं वयं सर्वत्र नयामः, सर्वत्र प्रसारयामः. संस्कृतं सरलम् इति कथम् उपस्थापयितुं शक्नुमः? केवलं लिखित्वा सर्वत्र प्रदर्शयति संस्कृतं सरलं, संस्कृतं सरलं. प्रयोजनमस्ति वा? अस्ति वा? मम भाषणं सर्वे अवगच्छन्ति? अवगच्छन्ति वा नास्ति वा? अस्तु, धन्यवादः. इदानीं संस्कृतं सरलमिति सर्वान् ज्ञापयितुम् एक एव उपायः, श्रोतुम् अवसरः कल्पनीयः. अहं ह्यः मध्याह्नपर्यन्तं तिरुवनन्तपुरे चिन्मय मिशन् तत्रत्य सभामण्डपे एकसप्ताहं यावत् एक कार्यक्रमं कृत्वा आगच्छन् अस्मि. सः कः कार्यक्रमः इत्युक्ते प्रातः 6 आरभ्य सायं 7 प्रायः 13 होरां यावत् संस्कृतेन भागवत प्रवचनं
एकसप्ताहं यावत् कृत्वा इदानीम् आगच्छन् अस्मि। तस्मादेव मम शब्दः अत्यन्त न्यूनः जातः, क्लेशम् अनुभवामि। कारणं 7 दिनेभ्यः प्रतिदिनं प्रायः 11 होरां यावत् पारायणं, श्रीमद्भागवत पारायणं, श्रीमद्भागवत प्रवचनं, मध्ये भजन, यत्सर्वमपि निर्देशादिकमपि संस्कृते। एवं वयं सर्वे आगच्छन्तु, उपविशन्तु इति अन्यान् वदामः, तदपि सर्वं संस्कृते। तादृश सम्पूर्णसंस्कृतमाध्यमेन भागवत सप्ताहः इति केरळे श्रीमद्भागवत सप्ताहः इति सप्ताह यज्ञः इति बहु प्रसिद्धः। सहस्रशः स्थानेषु प्रचलन्ति। कथम् इत्युक्ते प्रातः 6 वादने आचार्यः आरम्भं करोति। 3 वा 4 आचार्याः तत्र वेदिकायाम् उपविशन्ति। भागवतपारायणम् एकः करोति अथवा 2। तन्मध्ये मध्ये मध्ये अर्थविवरणं मलयाळभाषायां, तन्मध्ये भजन नामसङ्कीर्तनादिकं भवति। मध्याह्ने 1 होरा यावत् अथवा होराद्वयं यावत् विरामः भवति। सायङ्काले 4 वादने अथवा 6 वादने अथवा 7 वादने समाप्तिः। एवं सहस्रशः मन्दिरेषु भागवत सप्ताह यज्ञः इति प्रचलति। तस्मात् केरळे सर्वत्र महती प्रसिद्धिः सप्ताहयज्ञस्य, किन्तु केरळ मलयाळभाषायां। संस्कृतभाषायाम् एतत्तु अत्यन्त विरलः अस्ति, अपूर्वमस्ति। 10 वर्षेभ्यः पूर्वं 2013 तदानीमेव प्रथमतया तत्रैव अन्य चिन्मया सभामण्डपे मया संस्कृतभागवतसप्ताहयज्ञः कृतः 10 वर्षेभ्यः पूर्वम्। इदानीं द्वितीयः यज्ञः इदानीम् अस्मिन् वर्षे कृतमासीत्। एवं तत्र ये आगच्छन्ति ते संस्कृतं न जानन्ति, मलयाळभाषामेव जानन्ति, किन्तु ते सप्ताहं यावत् किं शृण्वन्ति? संस्कृतसम्भाषणं शृण्वन्ति। एकः उपायः एव, संस्कृतं श्रावयितुं कश्चित् उपायः। भवन्तः अपि यत्र यत्र गच्छन्ति तत्र तत्र सर्वत्र संस्कृतं श्रावयामः। अन्ये सर्वे शृण्वन्तु, ते अवगच्छन्तु संस्कृतं सरलम्। पुनः द्वितीयं संस्कृतं साध्यं। साध्यमित्यपि वयं कथं साधयामः? वयं यत्र यत्र गच्छामः तत्र सर्वत्र संस्कृतसम्भाषणं कुर्मः, तथा वयं साधयामः। पुनः अन्तिमम् अनिवार्यमिति अहं किमर्थम् उक्तवान्? भारतसंस्कृतेः सनातनसंस्कृतेः पुनरुज्जीवनाय संस्कृतम् अनिवार्यम्। अतः एतावदेव उक्त्वा विरमामि। संस्कृतं सरलं, संस्कृतं साध्यं, संस्कृतम् अनिवार्यम्। वयं सर्वत्र तथा दृढप्रतिज्ञां कृत्वा अग्रे गच्छामः। अहं किमर्थं मम केवलं मम इति वदामि इत्युक्ते केवलम् उदाहरणं वक्तुमेव अहं वदामि, अन्यथा न चिन्तयन्तु। मम पत्नी, पुत्रः, पुत्रीद्वयम्, एवमेव मातामही, गृहे सर्वेपि सदा संस्कृते एव सम्भाषणं कुर्वन्ति। तादृश एक पूर्णसंस्कृतगृहम्। तत्तु अन्यान् वयं दर्शयामः। संस्कृतं जीवति, मम जिह्वायां जीवति, मम कुटुम्बे जीवति, मम पुत्रस्य मुखे जीवति। अतः संस्कृतं सरलं, साध्यं,
अनिवार्यं। जयतु संस्कृतं, जयतु भारत। धन्यवादः उन्निकृष्णन् महोदयाय। प्रभावपूर्णं भाषणं महोदयस्य। अत्यन्तं सरलं तथापि अर्थगर्भितमासीत्। महोदयेन ये विचाराः प्रोक्ताः प्रायेण शास्त्रेषु प्राप्यन्ते तादृशाः एव विचाराः सरलभाषया उपस्थापिताः। यथा सर्वासां भाषाणां मूलं मातृरूपं संस्कृतम् इति इदं वचनं सम्प्रति विज्ञानिभिः युक्तिभिः च दर्श्यते। अस्माकं छात्रेषु अपि ये स्नातकोत्तरप्रथमवर्षम् अधीयानाः अधीतवन्तश्च ते जानन्ति, यतः भाषाविज्ञानमिति कश्चन विषयः पाठ्यक्रमे योजितः, लिङ्ग्विस्टिक्स् इति। तत्र यद् महोदयेन दर्शितं फादर् इति उच्यते, पितृशब्दादागतः। जर्मन् भाषायां पेटर् इति उच्यते, तत् महोदयेन बहु सम्यक् दर्शितम्। एवं फ्रेञ्च् भाषा भवतु या कापि भवतु भाषा, तत्र संस्कृतम् एव मूलम् इति तु युक्तियुक्तमेव अस्ति, तत् सत्यवचनं च। अन्यदपि प्रमाणं यदि इच्छामः, भगवान् महाभाष्यकारः पतञ्जलिमहर्षिः उपलब्धौ यत्नः क्रियतां सर्वे देशान्तरे इत्यादि वचनैः इममेव अर्थं प्रख्यापितवान् अस्ति। तत्र व्याख्यातृभिः सर्वे देशान्तरे इत्यत्र शाखारूपः अपि अर्थः कृतः उद्योते, अन्यत्र सर्वे देशान्तरे इति सामान्यार्थोऽपि शक्यते इति। एवम् इमे विचाराः महोदयेन बहु सम्यक् प्रतिपादिताः। विस्मयस्थानमिदं भाषणे सप्ताहं यावत् भागवतं व्याख्याय क्षीणः मे स्वरः इति उक्तवान्। क्षीणश्चेत् स्वरः ईदृशः, तर्हि तस्य पूर्णस्वरस्य गर्जनं श्रोतव्यम् एकवारं। महोदयाय हार्दाः धन्यवादाः। सम्प्रति अस्माकं शोधच्छात्रः भाषते संस्कृतवैभवज्ञानेन संस्कृतपरायणता इति विषयमधिकृत्य भाषते उत्तमघोषः। अमृतं मधुरं सम्यक् संस्कृतं हि ततोधिकं देवभोग्यमिदं यस्मात् देवभाषेति कथ्यते। संस्कृतसप्ताहम् उपलक्ष्य अत्र आयोज्यमानायां संगोष्ठ्यां समुपस्थितेभ्यः अतिथिवर्येभ्यः मम साष्टाङ्गं प्रणतिततिः। एवं उपमञ्चम् अधिमञ्चं च विराजमानेभ्यः यतिवरेभ्यः श्रद्धेयशिक्षकेभ्यश्च मम प्रोभिभावः। अग्रजेभ्यः अनुजेभ्यश्च मम शुभकामनाः। मया प्रोस्तोष्यमानः विषयस्तावत् संस्कृतवैभवज्ञानेन संस्कृतिपरायणता इति। विषयोऽयम् अतीव महान् वर्तते, तथापि समासेन सारभूततया उपस्थाप्यते मया। भारतस्य द्वे प्रतिष्ठे, संस्कृतं संस्कृतिश्च। संस्कृतं विना संस्कृतेः रक्षणं नैव सम्भवमस्ति। संस्कृतिः गता चेत् सर्वं गता। अतः वयं संस्कृतं जानीमः, स्वजीवने च तत् प्रयुञ्ज्महे, तेनैव अस्माकम् उन्नतिः स्यात्। परन्तु सम्प्रति संस्कृतेः अवमानना कारणादेव अस्माकं देशस्य इत्थं दुरवस्था सञ्जाता। कदाचित् अस्मिन्नेव जम्बुद्वीपे परसहस्रपुण्डरीकपटलपरिलसितायां पतत्रिकूलकूजितपूजितायां पर्वतश्रेण्यां विशालजटाधारिणः तपस्विनः तपस्तेपुः। कदाचित् अस्मिन्नेव जम्बुद्वीपे निर्झरझज्झरध्वनिध्वनितदिगन्तरम् आसीत् आवर्षव्यापि यज्ञधूमैः धूमायितं। पश्चिमपारावारप्रान्तप्रसूता रिङ्गतरङ्गभङ्गा गङ्गा उभयतः मन्दिरतटं पूतयन् प्रवहति स्म। एवम् आसीत् मन्दिरे मन्दिरे जयध्वनिः, तीर्थे तीर्थे घण्टानादः, मठे मठे वेदोद्घोषः। परन्तु सम्प्रति म्लेच्छगणदुराचार दुःखाक्रान्ता इयं वसुमती।
हैन्दवाः एव वैदिकधर्मध्वंसनशीलाः हैन्दवैरेव वेदाः विच्छिद्य वीथिषु विक्षिप्यन्ते धर्मशास्त्राणि उद्धूय धूमध्वजेषु धूमायन्ते पुराणानि च पादैः पिष्ट्वा पानीयेषु पात्यन्ते भाष्याणि च भ्रष्टयित्वा भ्राष्ट्रेषु भर्ज्यन्ते एवं क्वचित् धनानि लुण्ठ्यन्ते क्वचित् गावः हन्यन्ते क्वचित् परदाराः अपह्रियन्ते क्वचित् मन्दिराणि भिद्यन्ते एवं पातकपुञ्ज पिञ्जरितस्य अस्य धर्मस्य रक्षणार्थं संस्कृतेश्च ज्ञानम् अत्यन्तम् आवश्यकम् आबहुः कालात् अस्माकं सनातनपरम्परायाः भारतीयसंस्कृतेश्च परिचायकं परिवर्धकं परिपूरकं भवति इदं संस्कृतं संस्कृतज्ञानेन वयं प्राचीनवेदाङ्गादिशास्त्रं ज्ञातुं प्रभवामः तेन न केवलं वयम् अस्माकं ऋषिपरम्परां ज्ञात्वा श्रद्धा संस्कारवन्तः स्याम अपितु गणित ज्योतिष आयुर्वेदादि विज्ञानेन सर्वेषु क्षेत्रेषु वयं परां पदवीम् अधिगमिष्यामः एवं अस्माकं शास्त्राणाम् अवदानं वर्णयितुं भाषापि न्यूनायते किं नास्ति अस्माकं शास्त्रेषु साहित्यं पश्यतु आबहुः कालात् अस्माकं साहित्यं हिमालयवत् समृद्धम् अस्ति नैकाः कृतयः नैके कवयः सर्वे च स्वस्वक्षेत्रेषु अनन्याः उपमा कालिदासस्य भारवेरर्थगौरवं दण्डिनः पदलालित्यं माघे सन्ति त्रयो गुणाः अधुना संस्कृतवैभवस्य किञ्चित् निदर्शनं पश्यामः एकाक्षरश्लोकाः सन्ति अस्माकं यथा ननो ननुन्नो नुन्नो नो नाना नाना नना ननु नुन्नो नुन्नो ननुन्नेन नाने नानुन् ननुन्ननुत् दाददो दुद्द दुद्दादि दददो दुददी ददोः दुद्दादं दददे दुद्दे दादाद दददो ददः कः कौ के केक केकाकः काक काका ककः ककः काकः काकः ककः काकः कुकाकः का ककः कुकः काका काक कका काक कुका काक कका कक कुक काकाक काकाक कौका काक कुका कक लोला लाली लला लोला लीला लाला लला लला लेले लेला लला लीला लाला लोलील लालला एवं साहित्यं संस्कृतं विहाय जगति कुत्रापि नोपलभ्यते पश्यन्तु एवमस्ति द्व्यक्षरश्लोकः केवलं भकारं रकारमाश्रित्य श्लोकः घटितः भूरिभिर्भारिभिर्भीरा भूभारैरभिरेभिरे भेरीरे भिभिरभ्राभै रवीरुभिरिभैरिभाः इति एवं त्र्यक्षरश्लोकः दकारं बकारं नकारमाश्रित्य अयं श्लोकः देवानां नन्दनो देवो नोदनो वेदनिन्दिनां दिवं दुदाव नादेन दाने दानवनन्दिनः इति एकाक्षरपादकम् एकस्मिन् पादे एकः एव वर्णः आदौ जकारमाश्रित्य प्रथमपादः तकारमाश्रित्य द्वितीयपादः भकारमाश्रित्य तृतीयपादः एवं रकारमाश्रित्य चतुर्थः पादः जजौ जोजाजि जिज्जाजि तन्ततोति ततातु तत् भाभो भीभाभि भूभाभु रारा रिर रिरीररः इति एवं सर्ववर्णात्मक श्लोकः अत्र एकस्मिन्नेव श्लोके सर्वे वर्णाः क्रमेण व्यवस्थिताः कख खगी घांग चिच्छौ जाझां योटौ ठीडढाणः तथो दधी नपफर बाभिर्म्योरिल विशांसः इति एवं सर्वतो भद्रः प्रथमांशः यथा निर्मितः तस्यैव व्यत्यासेन द्वितीयांशः यथा देवाकानि तस्य व्यत्यासेन निकावादे इति एवं बाहिकास्व तस्य व्यत्यासेन स्वकाहिवा काकारेव भरे काका एवं प्रकारेण देवाकानि निकावादे बाहिकास्व स्वकाहिवा काकारेव भरे काका निस्वभव्य व्यभस्वनि इति सन्ति महायमकानि अपि तत्र सन्ति यथा प्रथमे पादे यथा वर्णाः सर्वेषु पादेषु तथैव वर्णाः परन्तु प्रतिपादम् अर्थः विद्यते विकासमीयुर्जगतीशमार्गणा विकासमीयुर्जगतीशमार्गणाः विकासमीयुर्जगतीशमार्गणा विकासमीयुर्जगतीशमार्गणाः इति एवं ललाममाधुर्यसुधाभिरामकं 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 ललाममाधुर्यसुधाभिरामकम् इति अधुना अस्माकं वर्णानाम् उच्चारणस्थानं पश्यन्तु
प्रत्येकं वर्णानाम् उच्चारणस्थानं निर्दिष्टमस्ति। अकुह विसर्जनीयानां कण्ठः, इचुयशानां तालु इत्यादि सूत्रैः वर्णानाम् उच्चारणस्थानं निर्दिष्टमस्ति। अतः सम्प्रति कस्य यदि कथने क्लेशः भवति, स्टैमरिंग इति दोषः भवति चेत् वैद्यः कथयति संस्कृतवर्णान् उच्चारयतु इति। संस्कृतवर्णोच्चारणेन मुखे विद्यमानानि स्थानानि स्पन्दनं लभन्ते, अतः सः दोषः गच्छति। अस्माकं संस्कृतभाषा अखिल भाषाणां जननी वर्तते एवं हिंदी भाषा, बंगो भाषा, ओडिया भाषा सर्वाः अपि भाषाः संस्कृत भाषायाः एव अपभ्रंशभूताः। किञ्चित् निदर्शनं पश्यन्तु। संस्कृत भाषायां पितृ इति, हिन्द्यां पिता इति भवति, आङ्ग्लभाषायां फादर, फरासी भाषायां पेदर इति। एवं मातृ, माता, मदर, मादर, त्री, तीन, थ्री, द्राई, दुहित्री, दुहिता, डटर, दुहितर, डटर, दुख्तर, तोख्तर इति। एवं संस्कृते अभिनयः, तमिल भाषायाम् अभिनयं, मलयालम भाषायाम् अभिनयं, तेलुगु भाषायाम् अभिनयमु, निश्चयः, निश्चयं, निश्चयं, निश्चयमु इति। गणिते अस्माकम् अवदानं पश्यन्तु। किं नास्ति अस्माकं, शून्यमपि अस्माकमेव। दशमाङ्कपद्धतिः, डेसिमल् सिस्टम् अस्माकं शास्त्रेषु एव वर्णिता। एवञ्च अस्माकं शास्त्रेषु एकस्माद् आरभ्य परार्धपर्यन्तं संख्याः परिगणिताः वर्तन्ते। अतः प्रसिद्धः श्लोकः एकं दशशतं चैव सहस्रम् अयुतं तथा लक्ष्यं च नियुतं चैव कोटिरर्बुदमेव च वृन्दं खर्वो निखर्वश्च शङ्खं पद्मश्च सागरः अन्त्यं मध्यं परार्धं च दशवृद्ध्या यथाक्रममिति। एवं आर्यभट्टः स्वकीये आर्यभटीये ग्रन्थे प्रथमतया एव वृत्तस्य परिधिव्यासयोः अनुपातस्य मूल्यं निर्धारितवान्। तदेव सम्प्रति पायमूल्यम् इति नाम्ना अस्माभिः ज्ञायते। एवमेव शुक्लयजुर्वेदीय बौधायन शुल्बसूत्रं वर्तते। तत्र द्विगुणित लम्बस्य द्विगुणित आधारस्य च योगेन द्विगुणित कर्णपरिमितिः लभ्यते, परन्तु संस्कृतं प्रति अवमानन कारणादेव अस्माभिः तन्न ज्ञायते। पाश्चात्याः तज् ज्ञात्वा पिथागोरस् थ्योरी इति नाम्नैव अस्मभ्यं बोधयन्ति। एवं ग्रहविज्ञाने पश्यन्तु। ग्रहाणां कक्षपथस्य स्वरूपं कीदृशमस्ति, ग्रहाणां स्वभावं वैशिष्ट्यं च कथं वर्तते, तत्सर्वं भास्कराचार्यस्य सिद्धान्तशिरोमणि इत्याख्ये ग्रन्थे वर्णितमस्ति। एवं पृथिवी एव सूर्यं परितः भ्रमति, न तु सूर्यः इति प्रप्रथमतया आर्यभट्टः एव प्रतिपादितवान्। एवं अस्माकं वराहमिहिरस्य बृहज्जातके मंगलग्रहविषये वर्णनं लभ्यते। तत्र एवं लिखितं चपलः सरक्तगौरः मज्जासारश्च माहेयः इति। सरक्तगौरः नाम मंगलग्रहः रक्तवर्णीयः, मज्जासारः नाम तत्र धूलिकाः सन्ति। एवं आधुनिकाः अपि कथयन्ति मंगलग्रहे उग्र तुषारखण्डाः वर्तन्ते, अतः मंगलग्रहः रक्तवर्णीयः इति। एवं अस्माकं शास्त्रेषु मंगलग्रहस्य नामान्तरमपि लभ्यते, कुजग्रहः इति। कुजग्रहः नाम भूमिपुत्रः, एतन्नाम्नैव ज्ञायते मंगलग्रहे जीवनसम्भावना वर्तते इति। एवं अस्माकम् आयुर्वेद विज्ञानं पश्यन्तु। आयुर्वेद विज्ञाने प्रसिद्धाः ग्रन्थाः सन्ति चरकसंहिता, अष्टाङ्गहृदयं, सुश्रुतसंहिता इति। चरकसंहितायां सर्वेषां रोगाणां मूलम् एकम् इति प्रतिपादितं। वातपित्तश्लेष्मानां वैषम्यात् सर्वेषां रोगाणाम् उद्भवः एवं सर्वेषां रोगाणां चिकित्सापद्धतिः अपि तत्र वर्णिता। एवं अष्टाङ्गहृदयं, तत्र रसायनतन्त्रं प्रतिपादितमस्ति। केन औषधेन कस्य औषधस्य योगेन तत् किं रोगोपशमकं भवति इति तत्र वर्णितम्। एवं जलौकस्य प्रयोगेन तत्र चिकित्सा पद्धतिः अपि वर्णिता। जलौकः नाम बङ्गभाषायां जोक् इत्युच्यते। एवं अस्माकं शरीरे यदि कुत्रापि क्षतस्थानं भवति तत्र जलौकः स्थाप्यते। जलौकः अशुद्धं रक्तं पिबति, अतः रोगः क्रमशः शाम्यति। एवं अस्माकमस्ति सुश्रुतसंहिता। महर्षि सुश्रुतः एव प्रथमतया शल्यचिकित्सां प्रतिपादितवान्। अधुना अतीव प्रसिद्धमस्ति प्लास्टिक् सर्जरी इति। तत्तु तदानीन्तनकाले सुश्रुतसंहितायां त्वक् प्रत्यारोपणम् इति नाम्ना सुश्रुतः तत्र वर्णितवान्। एवञ्च आधुनिकचिकित्सायां व्यवह्रियमानानि उपकरणानि कथं निर्मातव्यानि तदपि तत्रैव निवेदितमस्ति। तथा हि पशूनां पक्षिणां च मुखमण्डलं दृष्ट्वा अस्त्राणि निर्मातव्यानि इति तत्र प्रतिपादितं। सम्प्रति चिकित्सायां व्यवह्रियमानानि अस्त्राणि तथैव दृश्यन्ते।
एवं अस्माकमस्ति विमानशास्त्रं भरद्वाजस्य व्योमयानतन्त्रम् इति प्रसिद्धः ग्रन्थः। तत्र बहुविध विमानयन्त्राणि प्रतिपादितानि। प्रसिद्धमस्ति शकुनविमानं, रुक्मविमानं, त्रिपुराविमानम् इति। येषां निर्माणप्रकारः तत्र सुस्पष्टतया वर्णितः। एवं अस्माकं शास्त्रेषु किं नास्ति, कृषिविज्ञानं, मेघविज्ञानं, मृत्तिकाविज्ञानं। मेघविज्ञाने मेघं दृष्ट्वैव वयं ज्ञातुं शक्नुमः मेघात् वृष्टिः भवति उत वायुप्रवाहः। अतः शास्त्रेषु चत्वारः मेघाः अतीव प्रसिद्धाः। आवर्तश्चैव संवर्तः, पुष्करो, द्रोण एव च, चत्वारो जलदाः प्रोक्ताः आवर्त्यादि यथाक्रमम् इति। एवं कृषिपराशरे मृत्तिकाविज्ञानं, मृत्तिकां परीक्ष्य वयं ज्ञातुं शक्नुमः तत्र किं सस्यं सम्यक् भवति इति। एवं अन्ते इदमेव कथयामि, सर्वे पाश्चात्य अनुकरणं विहाय स्वसंस्कृतौ श्रद्धधानाः भवन्तु। एवञ्च स्वात्मानं भारतीय ज्ञान परम्परायाः प्रतिनिधित्वं कल्पयन्तः गर्वम् अनुभवन्तु इति। यावद् भारतवर्षं स्यात्, यावद् विन्ध्य हिमाचलौ, यावद् गंगा च गोदा च, तावदेव हि संस्कृतं। संस्कृतदिनस्य शुभाशयाः। सर्वेभ्यः धन्यवादाः। धन्यवादः उत्तमघोषाय। चित्रप्रदर्शनपूर्वकं सम्यक्तया तेन संस्कृतभाषागतवैशिष्ट्यं प्रकाशितम्। उत्तममासीत् उत्तमस्य। सम्प्रति अस्माकं मध्ये समागताः सन्ति परमपूज्याः श्रीमदात्मप्रियानन्दस्वामी महाराजाः। स्वामीपादाः रामकृष्ण मिशन विवेकानंद शैक्षणिक शोध संस्थानस्य सम्प्रति प्रतिकुलाधिपतयः सन्ति। स्वामिनां हार्दं स्वागतं व्याहरामः। सम्प्रति नेत्रकर्णरसायनम् इति कश्चन कार्यक्रमः। जयदेवकृतं दशावतारस्तोत्रं, तस्य स्तोत्रस्य गानं, तद्गतभावस्य प्रकाशार्थं नृत्यं, तदधिष्ठातृ देवस्य भगवतः श्रीकृष्णस्य चित्रं च अस्मिन् समये आविर्भवति। कार्यक्रमम् इमं साधयन्ति तन्मय बागची नारायणचन्द्र मेट्याः इति उभौ अपि नृत्यं कुरुतः। सजलकुमार सन्यालः चित्रम् आलिखति। तन्मय विश्वासः, अनिरुद्धवन्द्योपाध्यायः, सत्यजित् सामन्तः, अमृतांशु चक्रवर्ती, द्विजेन्दु हाजरा इति गाने भवन्ति। सप्तकः पालः इति अस्माकं गणितविभागीयः स्नातकोत्तरछात्रः मुरजवाद्ये सहकरिष्यति।
जगदीश हरे वसति दशन शिखरे हरणी कवलाना शशिनि कलंकलेव निमग्ना केशवधृता सुकर रूप केशवधृता सुकर रूप जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे समकर कमल वरेण कहाद्भुतशीलं ललित हिरण्यकशिपुतनुभिन्दं केशवधृता नरहरिरूप केशवधृता नरहरिरूप जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे छलयसि विप्रमणे बलिमान्धुतवामन मदनखनीरजनित जनपावन केशवधृता वामनरूप केशवधृता वामनरूप जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे क्षत्रिय रुधिरमणे जगदपगत पापं तपयसि पयसि शमित भवतापं केशवधृता विभूपतिरूप केशवधृता विभूपतिरूप जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे वितरसि
धन्यवादः छात्रेभ्यः। गीतं सुमधुरं, नृत्यं भावपूर्णं, चित्रं च स्फुटम् आविष्कृतं छात्रैः। अस्मिन् कार्यक्रमे समागतेभ्यः सर्वेभ्यः सम्प्रति धन्यवादार्पणावसरः। परमपूज्या स्वामिनः कथञ्चित् समयं प्रकल्प्य अत्र उपस्थिताः इति वयं धन्याः। स्वामिपादेभ्यः प्रणतिपुरस्सरं धन्यवादाः। अस्मिन् कार्यक्रमे आगत्य अतिथित्वेन भाषणं विहितवद्भ्यः के उन्निकृष्णन् महोदयेभ्यश्च धन्यवादाः। अत्र भाषणं कृतवते उत्तमघोषाय वेदघोषं कृतवद्भ्यश्छात्रेभ्यः, अत्र समुपस्थितेभ्यः सम्मान्येभ्यः अध्यापकेभ्यः, आदौ मङ्गलगीतं गीतवते स्वामी सर्वभद्रानन्दमहाराजाय च हार्दाः धन्यवादाः। अन्ये ये आश्रमवासिनः ब्रह्मचारिणः अत्र समागताः तेभ्यः धन्यवादाः। अस्माकं विभागस्य ये सेवाव्रतिनः कर्मचराः, संस्थायाः अन्ये च ये सेवाव्रतिनः, सर्वेषां कार्तज्ञं ज्ञापयामः। सम्प्रति समाप्तिवैदिकपाठः शान्तिपाठः आप्यायन्तु ममाङ्गानि इत्यादि। ॐ आप्यायन्तु ममाङ्गानि वाक् प्राणश्चक्षुश्रोत्रमथो बलमिन्द्रियाणि च सर्वाणि सर्वं ब्रह्मोपनिषदं माहं ब्रह्म निराकुर्याम् मा ब्रह्म निराकरोत् अनिराकरणमस्त्वनिराकरणं मे अस्तु तदात्मनि निरते य उपनिषत्सु धर्मास्ते मयि सन्तु ते मयि सन्तु। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु। यथाग्नेर्दाहिका शक्ति रामकृष्णे स्थिता हि या सर्वविद्या स्वरूपां शारदां प्रणमाम्यहम् शारदां प्रणमाम्यहम्।